ॐ श्री गुरुभ्यो नमः। हरिः ॐ। वक्रतुण्ड महाकाय सूर्यकोटिः समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वथा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। श्री दक्षिणामूर्त्यष्टकम् विश्वन्दर्पण दृश्यमान नगरी तुल्यन्निजान्तर्गतम् पश्यन्नात्मनि मायया बहिर्वो भूतै यथा निद्रया यः साक्षात् कुरुते प्रबोध समये स्वात्मानमेवाद्वयम् तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये। बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः माया कल्पितदेशकालकलना वैचित्र्यचित्रीकृतं मायादेव विजृम्भयत्यपि महा योगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत् साश्रितान् यत् साक्षात्करणाद् भवन्न पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये नानाचित्रकडोदरस्थित महातीव प्रभापास्वरं न्यायै यस्य दुसक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति त्वमेव पादमनुभात् एतत् समस्तं जगत् तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये देहं प्राणमपीन्द्रियाण्यपि चलाम् बुद्धिं च शून्यो विदुः श्रीबालान्तजटोपमास्त्वहमति अहमिति भ्रान्ता वृषौ वादिनः मायाशक्तिविलासकल्पितमहा व्यामोहसंहारिणे तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये राहुक्रस्तदिवाकरेन्दु सदृशो माया समाच्छादनात् सन्मात्रकरणोपसंहरणतो यो भूत्सुषुप्तः पुमान् प्रागस्वाप्समिति प्रबोध समये यः प्रत्यभिज्ञायते तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये पाल्यातिस्वपि जाग्रदातिषु तथा सर्वास्व्यवस्थास्वपि व्यावृत्तास्वनुवर्तमानमहमित्यन्तस्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजताय यो मुद्रया भद्रया तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये
तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। विश्वं पश्यति कार्यकारणतया तस्वामि सम्बन्धतः शिष्याचार्यतया तदैव पितृपुत्राद्यात्मना भेदतः स्वप्ने जागृति वा य एष पुरुषो माया परिभ्रामितः तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये। घोरं भान्त्यनलो नीलोऽम्बरमहर्नाथो हिमांशुः पुमान् नित्या भाति चराचरात्मकमिदै यस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते विमृशता यस्मात् परस्माद्विभोः तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। सर्वात्मत्वमिति स्फुटीकृतमिदै यस्मादमुष्मिंस्तवे तेनास्य श्रवणात् तदर्थमननात् ध्यानाच्च संकीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्धेत् तत्पुनरष्टधा परिणतं चैश्वर्यमव्याहतम् इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्रीगोविन्द भगवत् पूज्यपादशिष्यस्य श्रीमच्छङ्कर भगवतः कृतौ श्रीदक्षिणामूर्त्यष्टकं समाप्तम्। सौन्दर्यलहरी कर्त्रे सर्वमङ्गलदायिने सङ्गराचार्यवर्याय यतिराजाय ते नमः। शिवः सक्त्या युक्तः यति भवति सक्तः प्रभवितुं न चेदेवं देवः न खलु कुशलत् स्पन्दितुमपि अतस्त्वामाराध्यां हरिकरविरिञ्चातिभिरपि प्रणन्तुं स्तोदो वा कथमकृत पुण्यप्रभवति तनीयां सम्पांसुन् तव चरण पङ्केरुह भवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलं वहत्येनं सौरिः कथमपि सहस्रेण शिरसां हरसंशुद्ध्यैनं भजति वसितो धूलनवितिम् अविद्यानामन्तस्तिमिरमिहिरत् द्वीपनगरी जडानां चैतन्य स्तबकमकरन्द श्रुतिधरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति त्वतन्यः पाणिभ्याम् अभयवरतो दैवतगणः त्वमेका नैवासि प्रकटितवरा भीत्यभिनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणा वेव निपुणौ हरिस्त्वामाराध्य प्रणत जन सौभाग्य जननीं पुरानारी भूत्वा पुररिपुमपि शोभमनयत् स्मरोभित्वा नत्वा रदिनयनलेह्येन वपुषा मुनीनामभ्यन्तः प्रभवति हि मोहाय महताम्
तनुः पौष्पं मौर्वी मधुकरमयी पञ्च विसिकाः वसन्तः सामन्तः मलयमरुदायो धरनतः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अभाङ्गाते लब्ध्वा जगदितमनङ्गो विजयते क्वनत् काञ्ची तामा करिकलब्धकुम्भस्तननता परिक्षीणा मध्ये परिणदसरश्चन्द्रवदना धनुर्पान पासं तृणुमपि दधान करतलैः पुरस्तातास्तान्नः पुरमथिर्को पुरुषिकाम् सुधा सिन्दूर्मध्ये सुरविटपि वाडी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्गनिलयां भजन्ति त्वां धन्यः कतिचन सितानन्दलहरीम् महीमूलाधारे कमपि मणिपूरे हुदवहं स्थितं स्वादिष्टाने कृतिमरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि पित्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरते सुधातार तारैः शरणयुगलान्तर्विकलितैः प्रपञ्चन् सञ्चिन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिपमत्युष्टवलयं स्वमात्मानं कृत्वा स्वभिषिकुलकुण्डे गुहरिणी चतुर्भिश्रीखण्डैः शिवयुवदिभिः पञ्चभिरपि प्रभिन्नाभिः सम्पोहो नवभिरपि मूलप्रकृतिभिः सदुसत्वारिंशत् वसुतलकलाश्रत्रिवलयत्रिरेकाभिः सार्धं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुयिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यथा लोहसुत्यात् अमरललनायान्ति मनसा तपोपिर्तुस्प्राप्ताम् अपि गिरिशसायुज्य पदवीम् नरवर्षीयांसं नयन विरसन्नर्म सुजडं तवापाङ्गालोके पतितम् अनुता मन्दी सदसः फलद्वेणी पन्थाः कुचकलसविश्रस्तसिचयाः तटातृव्यत्काञ्च्यः विगलितदुकूला युवतयः शितौ षट्पञ्चाशत् विषमधिक पञ्चाशदुतहे उदये उदाशेत्वा षष्टिः चतुरधिक पञ्चाशदनिले दिवि त्रिषट्त्रिंशत् मनसि च चतुष्षष्टिरिदिये मयूकास्ते सामप्युपरि तव पादाम्बुजयुगम् सरस्योत्स्नासुत्थाम् शशियुतजटाजूडमकुटां वरत्रासत्राणस्फटिककटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निधत्ते मधुक्षीरद्राक्षा मधुरिमधुरीणाः पणितयः कवीन्द्राणां चेतः कमलवनपालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्याः तरुणतर शृङ्गारलहरी
कबीराभिर्वाक्भिः विततति सदां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्त्याद्यापि स्वां सगजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां पङ्क्तिरुचिभिः वसोभिर्वाग्देवी वदन कमलामोद मधुरैः तनुच्छायापिस्ते तरुणतरणि श्रीशरणिभिः दिवं सर्वामूर्तिम् अरुणिमणिमग्ना स्मरति यः भवन्त्यस्य त्रस्य मनहरणि शालीननयनाः सगोर्वश्या वश्याः कटिकदि नहीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमतस्तस्य ततः हरार्थान् ध्यायेत्यः करमहिषिते मन्मथकलां ससत्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमाप्सु प्रममदि रविन्तुस्तनयुगाम् किरन्तीमन्केभ्यः किरणनिकुरुम्बामृतरसं हृदित्वा माथत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणान्तर्पं समयदि सहुन्ताधिप इव स्वरुत्लुष्टान् दृष्ट्या सुखयति सुधा तारसिरया कटिल्लेका तन्वीं तपन शशिवैश्वानरमयीं निषन्नां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तः ददति परमाह्लादलहरीं भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतो वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीराब्धं शम्भोः अपरमपि शङ्खे कृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्नेतत्त्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा तव चरणयोर्या विरचिता तदा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वद्मुकुलितकटोत्तं करोत्तं समकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरितं विनाशङ्कीशानः भजत दददो याति निधनम् वितन्त्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरथो जपो जल्पशिल्पं
सकलमपि मुद्रा विरचना कपिः प्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामसन्देशः सुखमखिलमात्मार्पणदृश पर्यायः तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणी विपद्यन्ते विश्वे विदिशतमकाख्यादिविशदः कराळयक्ष्वेणम् कबलितवतः कालकलना न शम्भोस्तन्मूलम् तव जननि ताटङ्कमहिमा किरीटो वैरिञ्चम् परिहर पुरकैटभविदः कठोरे कोटीरे स्खलति जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसवमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहो भूतिम्भिः घृणभिरणिमाध्याभिरभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाचर्यन्तस्य त्रिनयन समृद्धिं तृणयतः महासंवर्ताग्निः विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमभिसन्धाय भुवनम् स्थितस्तत्तसिद्धिः प्रसव परतन्त्रैः पशुपतिः पुनस्मन्निर्बन्धात् अखिल पुरुषार्थैकगणना स्वतन्त्रं ते तन्त्रम् क्षितितलमवाति तदरदिधम् शिवशक्तिः कामः क्षितिरथरविशीतकिरणः स्मरोऽहं तच्छक्रः तदनुदपरामारहरयः अमीभिर्लेखाभिस्तिस्रुभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरेयो निर्लक्ष्मे त्रितय निदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरतिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवफलयाः शिवाग्नौ जुह्वन्तः सुरभिधृतधाराहुतिक्षतैः शरीरं त्वं शम्भोः शशिनिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अथ शेषशेषीत्ययमुभयः साधारणतया स्थितसम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारधिरसि त्वमापस्त्वं भूभिकोनिये त्वयि परिणतायान्नहि परम् त्वमेव स्वात्मानं परिणमयितु विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभ्रुषे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भो वन्दे परिमिलितपार्श्वं परपिता यमाराध्यन् भक्त्या रविशशिश्रुतीनाम विषये विरालोके लोके निवसति भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदौ व्योमजनकं शिवं शेवे देवीं
अपि शिवसमानौ व्यवसितां ययोः कान्त्यायान्त्याः शशिकिरणसारूप्यकरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवित् कमलमकरन्दैकरसिकं बधेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्या परिणतिः यदा दत्ते दोषात् गुणमखिलमध्यः पय एव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमेते सौवर्तं जननि महतीं ताञ्च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्थिस्फुरणया स्फुरन्नानारत्नाभरणपरिणस्थेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणं विषेवे वर्षन्तं हरमिहिरसप्तं त्रिभुवनम् तवाधारे मूले सहसमययालस्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाच्छुरण शबलं चन्द्रशकलं धनुःशौनासीरं किमिति न निबध्नाति धिषणाम् धुनोतु ध्वान्तन्नः स्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सगजमुपलब्धुं सुमनसः वसन्त्यस्मिन् मन्ये वलमथनवाटी विटपिनाम् तनोतु क्षेमन्नः तव वदन सौन्दर्यलहरी परिवाह श्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् अरालै स्वाभाव्यात् अलिकलभश्रीभिरलकैः परीतन्ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ते स्मरदघन चक्षुर्मधुलिहः ललाटल्लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशखलं विपर्यासन्न्यासाद् उभयमपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमतिरागाहिमकरः भ्रुवौ भुग्ने किञ्चिद् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुण धनुर्मन्ये सव्येतरकर गृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनमर्कात्मकतया
त्रिया मां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलित हेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीम् विशाला कल्याणी स्फुटरुचिसरयोध्या कुवलयैः कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तार विजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दैक रसिकं कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजयिनी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णम् गरुत इव पक्ष्माणि दधति पुराम्भेतुश्चित्तप्रशमरर रसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलो तं सकलिके तवाकर्णा कृष्ण स्मरशर विलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रत्रितयमिद मीशानदयिते पुनः स्रष्टुं देवान् द्रुहिण हरिरुद्रानुपरतान् रसः सत्त्वं बिभ्रत्तम इति गुणानान्त्रयमिव पवित्रीकर्तुन्नः पशुपतिपराधीन हृदये दयामित्रैर्नेत्रैः अरुणधवलः श्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तः धरणिधर राजन्यतनये तदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयन पैशून्यचकिताः निलीयन्ते तोये नियतमनिशेषाशफरिकाः इयं च श्रीबद्धच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशिचनि विघटय्य प्रविशति दृशाद्राघीयस्या दरदलितनीलोत्पलरुचा दवीयां सन्दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यः भवति न च ते हानिर्यता वने वा हर्मे वा समकरनिपातो हिमकरः हरालन्ते पालीयुगलमगराजन्य तनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गः दिशति शरसन्धान धिषणाम् स्फुरद्गण्डा भोगप्रतिफलितताटङ्कयुगलम्
चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुष्यतृष्यत्तव निरतमर्केन्दु चरणम् महावीरो मारः प्रमथपतये सच्चितवती सरस्वत्याः सूक्तिः अमृतलहरी कौशलहरी पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचरितशिरसः कुण्डलगणः क्षणत्कारैस्तारैः प्रतिवचनमाचष्ट इवती असौ नासा वंशः तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितं समृद्ध्यायत्तासां बहिरपि समुक्ता मणिधरः प्रकृत्या रक्तायाः तव सुदति दन्तच्छदरुचेके प्रवक्ष्ये सादृश्यं जनयतु पलौ विद्रुमलता न बिम्बन् तद्बिम्ब प्रतिफलन रागादरुणितं तुलामध्यारोढुं कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालं तव वदन चन्द्रस्य पिबतां चकोरानामासीततिरसतया चञ्चुजडिमा अतस्ते शीतांशोः अमृतलहरी माम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशभृशङ्काजिकदिया अविश्रान्तं पत्युः गुणगणकथाम्रेडन जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छच्छ विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यान् अपक्तशिरस्त्रैकवचिभिः निवृत्तैः षण्डांश त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकलाः विलीयन्ते मातः तव वदन ताम्बूल कबलाः विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैः अपलपिततन्त्री कलरवां निजा वीणावाणी निचुलयति चोलेन निभृतम् कराग्रेण स्पृष्टं तुहिनगिरिना वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोः मुखमुकुरवृन्तं गिरिसुते कथङ्कारं ब्रूमः तव चिबुकपौपम्यरहितम् भुजाश्लेषा नित्यं पुरदमयुतुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनालश्रियमियं स्वतश्वेता काला गरुबहुलजम्भालमलिना मृणालीलालित्यं वहति यदतो हारलतिका गले रेखास्तिस्रः गतिगमकगीतैकनिपुणे विवाहव्यानद् प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नाना विधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान युवते मृणालीमुद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौतिवदनैः
नखेभ्यः सन्त्रस्यन् प्रथममतनादन्दकरिपोः चतुर्णां शीर्षाणां समभयहस्तार्पणधिया नखानामुद्योतैः नमनलिनरागौ विहसतां कराणान्ते कान्तिं कथय कथयाम कथमु मे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षा रसछनम् समन्ते विस्कन्दे द्विपवदन पीतं स्तनयुगं तवेदन्नखेदं हरतु सततं प्रस्नुतमुखं यदा लोक्याशङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति अमूते वक्षोजौ अमृतरसमाणिक्य कुतुकौ असन्देहस्पन्दः नगपति पताके मनसि नः पिबन्तौ तौ यस्मात् अविदित वधू शङ्करसिकौ कुमारावत्यापि द्विरिदवदन क्रौचदलनौ वहत्यम्बस्तम्भे रमदनुज कुम्भ प्रकृतिभिः समारब्धा मुक्ता मणिभिरमलां हारलतिकां कुचा भोगो बिम्बादर रुचिभिरन्तः शबलितां प्रतापव्यामिश्रां पुरदमयुतु कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधर कन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिमहमनीय कवयिता हरक्रोधज्वाला वलिभिरवलीडेन वपुषा कबीरे तेनाभि सरसि कृतसङ्घो मनसि च समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमा बलिरिति यदेतत् कालिन्दी तनुतर तरङ्गा कृति शिवे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्दादन्योन्यं कुचकलशयोरन्तरगतं तनुभूतौ व्योम प्रविशदिव नाभिं कुहरिणीं स्थिरो गङ्गावर्तः सनमुकुलरोमावलिलता कलावालङ्कुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेः गिरिशनयनयनानौ विजयते निसर्गक्षीणस्य सनतटनभरेण क्लमचुषः नमन्मूर्तेर्नारी तिलकशनकैस्तृटयत इव चिरन्ते मध्यस्य त्रुटिततटिनी तीरतरुणा समावस्थास्तेम्नः भवतु कुशलं शैलतनये कुचौ सद्यस्विद्य तटघटितकूर्पासभिदुरौ कषन्तौ तोर्मूले कनककलशाभौ कलयथा तव त्रातुं भङ्गातलमिति वलग्नन् तनुभुवा त्रिधानन्दन् देवी त्रिवलिलवली वलिवल्लिभिरिव कुरुत्वौ विस्तारं शिदितरपदि पार्वति नित्यात् निदम्बाताचित्य त्वयि हरनरूपेण नितते अधस्ते विस्तीर्णः कुरुरयमशेषौ वसुमतीं निदम्ब प्राक्पारः स्थगयदि लघुत्वन्नयति च करीन्द्राणां शुण्डान् कनककदलीकाण्डपडली मुभाप्यामूर् स्वरुद्धाप्यां बत्युः प्रणदि कडिनाप्यां गिरिसुदे विधिज्ञे जानुप्यां विबुधकरिकुम्भत्वयमसि
पराजेतुं रुद्रं विगुणसरगर्भौ गिरिसुते निषङ्गौ जङ्गेते विषमविशिकोपाडमकृत यदग्रे दृश्यन्ते दशचरपालापादयुगली नः क्रच्छत्मानः सुरमगुडसानैकनिशिताः श्रुतीनामुत्थानः तदधि तवयो शेखरतया ममाप्येदौ मादक शिरसि दयया धेहि चरणौ ययोः पात्यं पादः पशुपति जडाजूडतडिनी ययो लाक्षा लक्ष्मी अरुणहरिचूडामणिरुचिकी नमो वाहं ब्रूमः नयनिरमणीयाय पदयोः तवास्मै त्वन्ताय स्फुटरुचिरसाक्लक्तकवदे असूयत्यत्यन्दं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवदनः कङ्गेलितरवे मृषागृत्वा गोत्रस्खलनमदवैलक्ष्यनमितं ललाडे पर्तारं चरणकमले थाडयति ते चिरातन्दक्षल्यं दहनकृतमुन्मूलितवता तुलाकोडिक्वाणैः किलिकिलिदमीशानरिपुना हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशाया निद्राणन् निशिचरमपागे च विशतौ वरलक्ष्मीपात्रं श्रियमधिसुजन्तौ समयिनां सरोजन् त्वत्पादौ जननि जयदश्चित्रमिह किं पदन्ते कीर्तीनां प्रबदमबदं देवि विबदां कदं नीदं सत्विः कडिनकमडी कर्परतुलां कदं वां बाहुभ्य मुभयमनकाले पुरपिता यदा दायन्नस्तं दृशति दयमानेन मनसा नगैर्नागस्त्रीणां करकमलसङ्गोष शशिभिः तरूणां दिव्यानाम् असदैव दे चण्डिचरणौ बलानि स्विस्तेभ्यः इसलयकाराग्रेण तददां दरिद्रेभ्यो भद्रां श्रियमणिसमन्हाय तददौ तदाने दीनेभ्यः श्रियमणिसमासानुसदृशीम् अमन्दौ सौन्दर्य प्रकरमकरन्दौ विहिरति तवास्मिन् मन्दार स्तबक शुभगे यादु चरणे निमञ्जन् मञ्जीवः करणचरणश्चरणताम् अजन्यास क्रीडा परिचयमिवारब्धु मनसः कलन्तस्ते कीलं भवनकलहं सा न जगति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणित तलादक्षाणां चरणकमलानं चारुचरिते कदास्ते मञ्जस्त्वं तृगिनहरिरुद्रश्वतपृतः शिवस्वच्छाया कटिति कपटः त्वदीयानां भासां प्रतिफलनरागारणतया शरीरे शृङ्गारक रसयव दृशां दोक्ति कुतुकम् अरालाकेशेषु प्रकृतिरसला मन्दहसिते शिरीशाभाचित्ते दृशदुपलशोभा कुचतटे वृषं तन्वी मध्ये पृतरुरसि रजारोह विषये जगद्रातुं शम्भो जयति करुणा काचितरुणा कलंग कस्तूरी रजनिकर बिंबंजलमयं कलाभिखत्पूरैः मरकतकरण्डन् निपीडितम् अदत्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निपीडयति नूनं तव कृते
पुरारातेरन्तः पुरमसि तदस्मच्चरणयोः सपर्या मर्यादा सरलकरणानाम सुलभा तथा हेते नीता शतमकमुखा सिद्धि मतुला तव द्वारोपान्तस्थितिभिरणिमन्थभिरमराः कलत्रं वैदात्रं गति गति भजन्ते न कवयः शिरोधेव्याखो वा न भवति पथि कैरपि धनैः महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामासङ्गः कुचवकतरोरभ्यशुलभः गिरीसामाहो देवी गिरामाहुर्देवी गृहिणीमागम विदः हरेः पत्नीं पद्मा अरसकचरीमध्रितनया दुरीया कावित्वं दुरतिगमनिस्तीम महिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी गदा काले मादः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्नेचनजलम् प्रकृत्या मूकानाम् अपि च कविता कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसता सरस्वत्या लक्ष्म्या विधिहरिसपत्नौ विहरते रते पातिव्रत्यं शिथिलयति रम्येन वपुषा चिरञ्जीवन्नेव शपितपशुपाशौ व्यतिकरः परानन्दाभिक्यं रसयति रसत्वद्भजनवा प्रतीपज्वालाभिः दिवसकरनीराजनविधिः सुधासुदे चन्द्रो फलजललवैरख्यरचना स्वकीयैरम्भोभिः सलिलनितिसौहित्यकरणं त्वदीयाभिर्वाग्भिः तव जननि वाचा स्तुतिरियम् इति परमहंस परिव्राजकाचार्यस्य श्री गोविंद भगवत्पूज्य पादशिष्यस्य श्रीमत्शंकर भगवत्पादकृतौ सौन्दर्यलहरी सम्पूर्णम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते राजाधिराजाय प्रशस्यतायिने नमो वयं वै श्रवणाय कुर्महे कामे कामान् कामन्मुक्तिं कामेश्वर्ये श्रवणाय दातु कुबेराय वै श्रवणाय महाराजाय नमः हर हर शंकर जय शंकर हर हर शंकर जय शंकर हर हर शंकर जय शंकर हर हर शंकर जय शंकर
ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम्